शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। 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 शुभं करोति कल्याणम् आरोग्यं धनसम्पदा
सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा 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 शत्रुबुद्धिविनाशाय
दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते।
शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते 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 शुभं करोति कल्याणम्
आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं सम्पदा शत्रुबुद्धिविनाशाय
दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते।